नमो नमः। ई स्नातकोत्तर पाठ्यक्रमे भवतां समेषां छात्राणां हार्दिकं स्वागतम् अभिनन्दनं च। इदानीं ज्योतिषगणित विषये चतुर्दश पत्रे सिद्धांत तत्व विवेकस्य चतुर्थ खण्डः निर्धारितो वर्तते इति भवन्तः जानन्ति। तत्र पञ्चदशा पाठ योगतारा एवं सप्तर्षि वर्णनं इति वयं पठामः। आदौ जिज्ञासा जायते किं नाम योगतारा। तारकाणां योगः योगतारः उच्यते। यथा आकाशे द्वे नक्षत्रे एकस्मिन् दृक्सूत्रे युगलरूपेण दृश्येते तदा नक्षत्रद्वितीयस्य तारासंज्ञा योगतारासंज्ञारूपेण ज्ञायते। एवं क्रतु पुलह पुलस्त्य अत्रि अंगिरा वशिष्ठ मरीचि सप्तर्षीणां सप्तर्षिमण्डल संज्ञा कृता। तत्र योगताराः अर्थात् उत्तरदिक् गताः योगताराः योगतारारूपेण कथ्यन्ते। तत्र पूर्वदिक् गताः ताराः योगतारः उच्यन्ते। पश्चिमदिक् गताः ताराः योगतारः उच्यन्ते। उत्तरदिग्गताः ताराः योगताराः उच्यन्ते। दक्षिणदिग्गताः ताराः योगताराः कथ्यन्ते। यथा उदाहरणरूपेण वयं वक्तुं शक्नुमः। यथा पूर्वाफाल्गुनि उत्तराफाल्गुनि पूर्वाभाद्रपद उत्तराभाद्रपद पूर्वाषाढा उत्तराषाढा विशाखा अश्विनी मृगसराः एषां नवनक्षत्राणां योगतारा संज्ञा उत्तरदिग्गताः कृताः आचार्यैः। अस्य पाठस्य उद्देश्यानि सन्ति। आदौ भग्रयुतौ नक्षत्राणां मध्ये योगताराः स्वरूपं प्रतिपादयितुं दक्षा भविष्यति। सप्तर्षिमण्डले स्थितनक्षत्राणां ध्रुवशरीयोः प्रदेशः प्रतिपादयितुं निपुणः भविष्यति। ततः ध्रुवशरीयोः प्रदेशस्य स्वरूपं स्थितिं च ज्ञातुं कुशलः भविष्यति। ग्रहैः सह योगताराणां सप्तर्षीणां च संयोगज्ञानेऽपि कुशलः भविष्यति। भग्रयुतौ तस्य ज्ञाने तद्विषयगणनायां दक्षता आयाति। इदानीं भवतां समक्षं पाठस्य परिचयः उपस्थाप्यते। अथ अत्र किं नाम योगतारा इति प्रश्ने सति तु सर्वप्रथमं मनसि एवं सम्प्रधार्ये यदा आकाशे दृश्यमानानि नक्षत्राणि भूतलताभृशं योजनात्मकदूरे अष्टमे गोले स्थितानि सन्ति। नक्षत्रेषु एकाकिनि नक्षत्राणि अल्पकानि प्रायेण द्विकानि बहुकानि वा लभ्यन्ते। आकाशे प्रायेण परस्परम् अतिसामीप्ये भाजमाने द्वे नक्षत्रे दृष्टिः गोचरो भवता। एते नक्षत्रे नक्षत्राणां द्वितीयम् इति उच्यते। एतेषां द्वितीयानां मध्ये कतिपयानि द्वितीयानि द्विकनाम्ना प्रसिद्धानि सन्ति। ये द्वे नक्षत्रे परस्परम् अतिदूरत्वं भाजमानानि एकस्मिन्नेव दृक्सूत्रे तिष्ठतः युगलरूपेण दृश्येते च ते केवलं नक्षत्रद्वितीयं भवति। एतस्यैव नक्षत्रद्वितीयस्य योगतारा इति संज्ञा आचार्यैः कृता अस्ति। यतो हि ग्रहनक्षत्राणां परस्परयुतौ योगतारायाः ज्ञानम् अपेक्षितं स्यात्। एतावता पाठेऽस्मिन् प्रथमतः फाल्गुन्योर्भाद्रपदयोस्तथैवाषाढयोर्द्वयोः इति प्रकारेण योगतारकाणां स्वरूपं प्रदर्शितानि सन्ति। एतदनन्तरं कथं प्रोत युतेः विशेषविषये नक्षत्रविशेषाणां विवेचने सप्तर्षीणां ध्रुवक्षरयोः कथनं शाकल्यसंज्ञकमुनिना कथितासमानाः इति प्रकारेण वर्णयितुं सक्षमाः भविष्यामः। एतदनन्तरं नक्षत्राणां ध्रुवशरयोः
प्रदेशयोः विवेचने तदभिषेकं मुनीश्वरमतम् इत्थं भगोले वसति मुनीनाम् इति प्रकारेण सुष्ठु विवेचनैः सोपत्तिकं दत्तम् अस्ति। तत्र ग्रंथकारेण अन्यथा अनुपत्य विभिन्न कल्पनायां अनुपत्ति दर्शनेन विवेचनं कृतम्। एतद् अग्रिमप्रकरणे लोकप्रसिद्धाः मुनियो नाते स्युरिति प्रकारेण मुनीश्वरमतो मतोपरि सापेक्ष ग्रंथकारोक्तविवेचनं वर्णितम् अस्ति। एतद् अनन्तरम् अद्यापि कैश्चिद् अपि नरेगति रारिवर्यैः इति रीत्या ग्रंथकारेण सप्तर्षिविषये यत् वराहमिहिराचार्यस्य चर्चाम् आचरति तद् अत्र विस्तरेण दत्तम् अस्ति। पाठान्ते पाठसारांशिका ग्रन्थसन्दर्भसहिता एव च पञ्चदशसङ्ख्यकाः वस्तुनिष्ठप्रश्नाः समुपस्थापिताः सन्ति। इदानीम् एतेन पाठेन सम्बद्धानि पारिभाषिकपदानि उच्यन्ते। आदौ इनैकदिक्सूत्रम्। इनैकदिक्सूत्रं नाम रविबिम्बकेन्द्रगत एकस्मिन् एव दृष्टिसूत्रम्। इतः परं चन्द्रचिह्नम्। चन्द्रचिह्नं नाम चन्द्रकक्षास्त चन्द्रबिम्बोपरिगत भूकेन्द्रैकसूत्रम्। भमण्डले यत्र लग्नं भवति तत्र स्थानं चन्द्रचिह्नम् इति संज्ञा आचार्यैः कृता। कपालः गोलार्ध यामोत्तरवृत्तात् पूर्वे पूर्व वा प्राक् कपालः पूर्वगोलार्धः, पश्चिमे परे वा पश्चिम कपालः पश्चिम गोलार्धः इति उक्तः। स्वी कक्षा यो ग्रहो यस्मिन् वृत्ते भ्रमति सा तस्व स्वी कक्षा इति उच्यते। वित्रभं नाम अमान्तकालीन लग्नस्य राश्यंशात्मकमानात् राशित्रयहीने सति सा क्रान्तिवृत्ते यस्मिन् स्थाने भवति तत् स्थानं वित्रस्थानम् उच्यते। एतेन पाठेन सम्बद्धं वृत्तचित्रं प्रस्तूयते। भग्रहयुतिः नाम नक्षत्रग्रहयोः युतिः योगः उच्यते। भग्रयुतिवशात् योगतारायाः ज्ञानं क्रियते। भग्रयुतु त्रयः बिन्दवः महत्वपूर्णाः सन्ति। आदौ नक्षत्राणि, तत्र अश्वन्यादि सप्तविंशति नक्षत्राणि सन्ति योगतारास्वरूपम्। सप्तविंशति नक्षत्राणां द्विनक्षत्रयोगेन त्रिनक्षत्रयोगेन कीदृशी आकृति आकाशे निर्मीयते तथा तारकाणां कीदृशं स्वरूपं जायते योगताराश्वरूपम् इति उच्यते। सप्तर्षीणां क्रतुः पुलः पुलस्त अत्रि अङ्गिरा वशिष्ठ मरीचि सप्तर्षीणां सप्तर्षिमण्डल संज्ञा कृता। सप्तर्षीणां ध्रुवकाः सराः च सिद्धान्तग्रन्थेषु आचार्यैः कथिताः प्रतिपादिताः। आदौ पाठारम्भः उपस्थाप्यते। अथ अत्र नक्षत्रैः सह सूर्यादिग्रहाणां युतिप्रसङ्गे प्रथमम् अश्वन्यादीनां सप्तविंशतिनक्षत्राणां ध्रुवसरयोः प्रदेशकथनपूर्वकैः तेषां ध्रुवांसाः कथिताः आचार्यैः तथा च तेषां कदं प्रोतिये सरांसानां विवेचनं पूर्वप्रकरणे कृतः वर्तते। अथात्र तदन्तरं च तत्सप्तविंशतिनक्षत्राणां मध्ये यानि एकैकानि तान् विहाय अन्ये द्विकानि योगतारारूपाणि नक्षत्राणां स्वरूपाणि तथा सप्तर्षिविषयध्रुवसरप्रदेशानि प्रदर्शयामः। तद्यथा अथ योगताराकथनविषयेऽपि उक्तम्।
फाल्गुन्योर भाद्रपदयोः तथैवासाढयोर्द्वयोः विशाखास्विनी सौम्यानां योगतारोत्तराः स्मृताः। पश्चिमोत्तरतारायां द्वितीया पश्चिमे स्थिता हस्तस्य योगतारा सा सर्वविष्ठायाश्च पश्चिमा ज्येष्ठा श्रवणमेत्राणां बालस्पत्यश्च मध्यमा भरण्याग्ने पित्र्याणां रेवत्याश्चैव दक्षिणा रोहिण्यादित्यमूलानां प्राचीसार्पस्य चैवहि यथा प्रत्यवशेषाणां स्थूला स्याद्योगतारकाः। अस्य श्लोकस्य अयम् आशयः। अथ फाल्गुन्योः नाम पूर्वोत्तरफाल्गुन्योः भाद्रपदयोः नाम पूर्वोत्तरभाद्रपदयोः तथैव आषाढयोः नाम पूर्वोत्तराषाढयोः द्वयोः विशाखा अश्विनी सौम्यानां मध्ये उत्तराः ताराः योगताराः स्मृताः कथिताः। अथ पश्चिमोत्तरतारायां या द्वितीया तारा पश्चिमे स्थिता सा हस्तस्य योगतारा इति उच्यते। सर्वष्ठायाः च नाम धनिष्ठायाः या पश्चिमा तारा सा योगतारा कथ्यते। अथ वारस्पत्यस्य तथा ज्येष्ठा श्रवण मैत्राणां च मध्यमा तारा योगतारा स्यात्। अथ भरणी आग्ने पित्र्याणां रेवत्याश्च दक्षिणः दक्षिणाः एव योगताराः स्युः। अथ रोहिणी आदित्य मूलानां सार्पस्य च प्राचीनां पूर्वभागे या तारा सा एव दक्षिणः योगतारः स्युः। यथा हि प्रत्यवशेषाणां नक्षत्राणां योगतारकाः स्थूलाः भवेयुः। अतः नोक्ता। अथ सप्तर्षि विषयक चर्चां कथयति आचार्यः। साकल्य संज्ञ मुनिना कथितासवाणाः सप्तर्षि तारक भवा ध्रुवकाश्चलाश्च एषां सदैक रविवर्ष भवागतिश्च लिप्ताष्टकं त्वथ च तद्वचनं किलैव। अस्य श्लोकस्य अयम् आशयः आचार्यः प्रतिपादयति। अथ सप्तर्षि तारक भवानां सप्तर्षि नक्षत्रोत्पन्नाः समानाः ससराः चलाः ध्रुवकाः च साकल्यसंज्ञमुनिनः कथिताः। एषां गति एकरविवर्ष भवानाम् एकस्मिन् सौरवर्षे तु सदा लिप्ताष्टकं नाम अष्टौ विकलाः स्युः। अथ किल तद्वचनं नाम शाकल्योक्तम् एवं स्यात्। सप्तर्षि तारक भवाः समान ध्रुवकान् आचार्यः प्रतिपादयति कथयति च। युवादौ विष्णुतारायाः कृतुभाग्ये व्यवस्थिता प्राच्यां त्रिभागै कुलः पुलस्त्योत्तो तदांसकैः अत्रिस्ततस्त्रिभागै अङ्गिरः अष्टभिस्तथा वसिष्ठा सप्तभिर्भागैः तस्मान् मरीचिर्दशभिस्तथा प्रत्यब्धं प्राग्गतिस्तेषाम् अष्टौ लिप्ता मुनीश्वरैः वाणार्थाः भूसराः खार्ताः षड्वाणाः सप्तसायकाः षड्भिः नवो रसा तेषां विक्षेपांसः स्युरुत्तराः। अस्य श्लोकस्य अयम् आशयः वर्तते। अथ युवादौ विष्णुतारायाः नाम सप्तर्षितारायाः कृतुः वाद्ये नाम राशिचक्रस्य आरम्भे व्यवस्थिता व्ययनांसे अवस्थिता इत्यर्थः। पुलः त्रिभागैः प्राच्यां स्थितः अतो तदांसके पुलस्तयः स्थितः ततः त्रिभिः भागैः अत्रि आकाशे स्थितः वर्तते ततः अष्टविभागैः अङ्गिरः आकाशे व्यवस्थितः वर्तते तस्मात् सप्तविभागैः वसिष्ठः आकाशे स्थितः वर्तते ततः दशविभागैः मरीचिः आकाशे व्यवस्थितो वर्तते। तेषां प्रत्यवधं
अष्टौ लिप्ताः प्राग्गते इति मुनीश्वरैः शाकल्यैः कथिताः। अथ क्रमेण वाणार्थाः पञ्च पञ्च, भूसराः पञ्च एक, खार्थाः खानां शून्यम्, अर्थाः पञ्च इति आहत्त पञ्च शून्यम्, षड् वाणाः, षड् वाणाः पञ्च, पञ्च षड्, सप्तसायकाः, सप्तसायकाः पञ्च, अङ्कानां वामतो गति इत्यनेन पञ्च सप्त, षष्टिः, नवोरसाः, नव नव शून्यम्, रसाः षट् आहत्य षष्टिः। तेषां सप्तर्षीणाम् उत्तराः विक्षेपांसाहानां सरांसाः भवेयुः। आकाशे भव्रते सप्तर्षीणां स्थानानि उच्यन्ते। क्रतुः शून्यांशे आकाशे स्थितः, पुलः त्रयांशे स्थितः, पुलस्तयः दशांशे स्थितः, अत्री त्रयांशे स्थितः, अंगिरः अष्टांशे स्थितः, वशिष्ठः सप्तांशे स्थितः, मरीचिः दशांशे भव्रते स्थितः वर्तते। आदौ जिज्ञासा जायते किन्नाम भव्रतम्, भव्रतम् नाम क्रांतिवृत्तम्, क्रांतिवृत्तम् नाम कदम स्थानान् नवत्यंशैः कृतं वृत्तम् क्रांतिवृत्तम्। भव्रते सप्तर्षीणां स्थानानि तत्र प्रतिपादितानि सन्ति। आकाशे ध्रुवात् परितः तेषां प्रभयवशेन भ्रमणं दृश्यते, तत्र स्वरूपं चित्रमाध्यमेन तत्र पृष्टूयते। क्रतुः ततः परं पुलः, ततः परं पुलस्तयः, ततः परं अत्रिः, ततः परं अंगिरः, ततः परं वशिष्ठः, ततः परं मरीचिः। सप्तर्षीणां तत्र मण्डलम् आकाशे तत्र द्रष्टुं वयं शक्नुमः। तत्र आकाशे सप्तर्षिमण्डलं प्रकाशितं भवति। अथ एतद् विषयक मुनीश्वर सम्मतिं वर्णयति। इत्थं भगोले वसति मुनीनां नेविसंगता, अन्यथानुपत्या अतः सार्वभौमेन्नतोदितः, सनेरूर्ध्वं भगोलाधा कक्षा स्वं कदम्बतः, स्वस्वेषु कोटिभागोत्थो लघुवृत्तोऽन्वितः सदा, मुनिवर्षशतैनेकं प्राग्गत्याघं भुनक्ति वै भव्रतस्यानुरोधेन कल्पनीयं बुधै स्मृतः। अर्थात् अस्य श्लोकस्य अयम् आशया अथ भगोले वसति मुनीनां प्राणप्रसिद्धानां सप्तर्षीणाम् इत्थं साकल्योक्तदिशा अन्यथा अनुपत्या नाम भिन्नकल्पनायाम् अनुपत्तिदर्शनेन सार्वभौमे अन्यथा उदितानां कथिता तस्य संगता नैव। यथा शनेः शनिकक्षाता ऊर्ध्वं भगोलाध सौम्यकदम्बतः, स्वस्वेषु कोटिभागोत्था नाम स्वस्वसरांश कोट्यंश, व्यासार्धोत्पन्न लघुवृत्तोन्मिता लघुवृत्तप्रमिता तेषां कक्षा। मुनिः अगस्त्योः सदा वर्ष सतेनैव प्राग्गत्या एकं भं राशिं भुनक्ति। इयम् एतादृशी कल्पना बुधैः भव्रतस्य अनुरोधेन स्मृतः उक्ता इति। अर्थात् ध्रुवं परितो भ्रमणशीलाः ये सप्तर्षी संज्ञया प्रसिद्धाः सप्तसंख्यकाः तारा, ते नहि वास्तव सप्तर्षया पुलाहादि पुलाहादि सप्तर्षिभिः सह तेषां संगता नैव एतद् भिन्ना एव इति। अथ तन्मतम् आक्षिपति। तद्विषये तत्र आक्षेपः क्रियते तत् सिद्धान्ततत्त्वविवेककारेण कमलाकरभट्टेन आक्षेपः कृतः। लोकप्रसिद्धा मुनियो न ते स्युः ये प्रोक्तबाणध्रुवकानुरुद्धाः, नान्येऽपि केचित् कुहिचित् प्रसिद्धा तेषामतोस्तत्
तेसा मतोस्त्यत्र कथं प्रतीयते यैर्गोल तत्त्वं विवृतं हि तैश्च सूर्यादिभिर्नैव विशेष एव प्रोक्तासु शास्त्रेस्ति गतिर्मुनीनां अतो न युक्त्या दिविगोलरीत्या सप्तर्षयो यत्र नृणां प्रसिद्धा स्थिता ध्रुवासन्नतया सदैव भगोलगास्ते किल यत्र तत्र दृष्टाश्चला नैविविदावगम्याः। अर्थात तत्र भास्करं प्रति कमलाकर भट्टः आक्षिपतिः आक्षेपं करोति ये च भव्रतात् बाणध्रुवकानुरुद्धाः प्रोक्ताः नाम पठित निज सरांतरे निरेण में साधितः पठित निज ध्रुवांतरे वर्तन्ते ते लोक प्रसिद्धाः सकल जन विदिताः एवं पुराण प्रसिद्धि वार्तया वर्णनी चरित्राः ते खस्ताः मुनिया नः स्युः। परन्तु क्वचित् कुत्रचित् अन्येऽपि प्रसिद्धाः मुनयो न सन्ति तदा ते के इत्थं तेषां कथं प्रतीतिः विश्वासः यैः हि सूर्यादिः देवैः गोलस्य तत्त्वं विवृतं व्यक्तीकृतं तैः एषः विशेषः स्वशास्त्रे नेप्रोक्तोऽस्ति अतो मुनीनां दिवि आकाशे गतिरिति गोलयुक्ता न युक्ता इति। नृणां मनुष्याणां समाजे प्रसिद्धाः सप्तर्षयः सदैव ध्रुवासन्नतया स्थिताः सन्ति ते यत्र तत्र भगोलगा दृष्टाः ते चलाः गमनशीला नैव इति विदाः विद्वांसः अवगम्यते। तद्विषये सप्तर्षीणां विषये योगतारकाणां विषये च वराहमिहिराचार्ये चर्चाम् आचरति अद्यापि कैरपि नरैः गतैरार्यवर्यैः दृष्टा नयात्र कथिता किल संहिताशु तत्काव्यमेभिः पुराणवदत्र तद्य तैनेव तत्त्वविषयं गदितुं प्रवृत्ताः प्रोक्ता ऋषीणां ध्रुवकाश्च सप्तो भिन्नानि तदवानि निजेषु गानि स्वस्वप्रदेशक्रमतो भव्रतात्तद् बाणसप्तर्षवशात् कथञ्चित् प्रसिद्धसप्तर्षभवाकृतिर्ना ते तद्विभिन्ना गदिता मुनीन्द्रैः एवं पुराणेष्वपि ते निरुक्ताः सप्तर्षया प्राग्गमनानुकूलाः यद्दर्शनानर्यमथार्यमेतत् द्वयं स्वतन्त्राः कथयन्ति तत्र प्रमाणमेवास्ति वचो मुनीनाम् अतस्तदुक्तेर्गतिर्रस्त्वयस्यम् प्रायोथ ते च मुनिया किल देवतांसा दृग्गोचरा नहि नृणाम् इह सत्फलाप्ते तत् स्थापनस्य दिनगार्थमलङ्कृतास्ति सा प्राग्गतिर्मुनिवरै भगता मुनीनां ननु तर्हि कथं तेषां सरा उक्ता पृथैव ते देवांसाङ्गीकृतानां च तदर्थं त्वं बुधा शृणु पूजनान्ते परं तेषां ध्यानमावश्यकं शतां तदर्थं तत् स्थितिद्वारा स्वतन्त्रै रुदिता किल। अस्ति श्लोकस्य अयम् आशयः आचार्यः कमलाकर वराहमिहिराचार्यः प्रतिपादयति। अथ अद्यापि कैरपि आर्यवर्यैः नरैः किन्तु वराहमिहिराचार्यैः संहितासु नाम बृहत्संहितासु या तेषां सप्तर्षीणां गति कथिता सा न प्रत्यक्षवेदेन दृष्टा अर्थात् तैरपि प्राचीनलेखदर्शनेनैव लिखिता तन्निर्मितं संहितारूपं पुस्तकं काव्यरूपं पुराणवत् प्राचीनगल्पप्रबन्धवद् अस्ति। अतस्ते वराहमिहिराचार्याः तत्त्वविषयं गदितुं नेप्रवृत्ताः वस्तुतः तत्कृताः संहिताः नानाविषये गभीराः अतीव दर्शनीयाः वर्तन्ते। सिद्धान्ते च पञ्चसिद्धान्तिका तत्कृता वर्तते सा प्रायो भट्टेन न अवलोकिता तच्चर्यायाः अभावात् तत्र भव्रतात् स्वस्वप्रदेशक्रमात् स्वस्वध्रुवरास्याद्यन्तप्रदेशतः तद्
तद बाण सप्तर्षि वशात नाम तत तत्सरांतरित सप्त नक्षत्र वशात कथिंचित प्रसिद्धा प्रत्यक्ष गोचरी भूता सप्तर्षाणाम भवानाम संबंधिनी आकृति न सिद्ध्यति। ते सप्तर्षिः तु मुनीन्द्रैः तद विभिन्नाः नाम इति प्रतिपादित भिन्नाः गदिताः। एवं पुराणेष्वपि ते सप्तर्षयः प्रागगमनानुकूलानां पूर्वाभिमुखचलनशीलाः निरुक्ताः। यत् दर्शनानार्हम् अदर्शनयोग्यं वा अर्हं दर्शनयोग्यं वस्तु एतद्वये विषये मुनीनां वचनमेव प्रमाणं स्वतन्त्राः कथयन्ति। अतः तदुक्तेः मुनियुक्तेः कारणात् तेषाम् अवश्यं गतिरस्तीति सिद्धम्। अतः तेषां गतौ सिद्धायां प्रायो बाहुल्येन ते मुनयः सप्तर्षयः किल देवतांसाः सन्ति। ते च इह भूलोके नृणां मनुष्याणाम् अकृतसुकृतीनां सत्फलाप्त्यै दृग्गोचराः नहि भवन्ति। अर्थात् यदि पापिनामपि तेषां दर्शन सौलभ्यं भवेत् तदा पापोचित फलं नरकवास कथं संभविष्यति इति विदेहे नियमभंगापत्य ते अलक्षिताः दूरगताश्च अतिष्ठन्। तत् स्थापनस्य कारणं तु मुनीनां सा भगता प्राग्गति दिनगार्थम् अलंकृता अस्ति इति वर्तते। ननु देवांसानां अंगीकृतानां तेषां मुनीनां तेसराः द्रवाश्च किमर्थं उक्ताः। तदर्थम् उत्तरं हे बुध त्वं शृणु। तद् उत्तरं तु पूजान्ते जपादौ तेषां सतां साधूनां परं ध्यानम् आवश्यकम्। ध्यानं तु स्वरूपप्रतिपादन मन्तरा न सम्पद्यते। तदर्थं तत् स्थितिद्वारा तैः स्वतन्त्रैः स्वच्छन्दकल्पकैः नहि पूर्वार्षमतैकावलम्बिः ते सप्तर्षयः उदितानां कथिताः इति। अस्य पाठस्य सारांशरूपेण वयं वक्तुं शक्नुमः। अत्र अस्मिन् पाठे तत्र यदा आकाशस्थ भगोले अश्विन्यादि सप्तविंशति नक्षत्राणां तत्र ध्रुवांसाः सरांसाः च प्रतिपादिताः सन्ति तथा अगस्त्यादि सप्तविशेष नक्षत्राणां च मध्ये बहूनि द्विकानि अर्थात् योगतारारूपाणि नक्षत्राणि सन्ति। अस्य पाठस्य अध्ययनेन सप्तर्षि विषयक ध्रुवांसाः सरांसाः चैव भवन्तः सर्वे छात्राः ज्ञातवन्तः। सप्तर्षीणां भगोले स्थितिरपि ज्ञातुं सुगमनेनैव शक्यते। सप्तर्षीणां विषये मुनीश्वर वराहमिहिराचार्याणां मतानामपि बोधनं ज्ञानं च जातम्। अश्विन्यादि सप्तविंशति नक्षत्राणाम् अगस्त्यादि सप्तविशेषनक्षत्राणां तथा च सप्तर्षीणां विषये समीचीनतया ज्ञातम्। तत्र योगतारः सप्तर्षीणां विषये भवन्तः सर्वे छात्राः ज्ञातवन्तः अधीतवन्तः तथा इति उक्त्वा ब्रह्मामि। जयतु संस्कृतं, जयतु भारतम्।